प्रजननं मे स्तुरसवीरगुं सर्वगणगो सस्तये शनि प्रजा शनि पशु शनि लोक शन्यभय शनि अग्निः प्रजं बहुरं मे करोतन्नं पयोरेतोऽस्मात् दत्ता कर्पूरगौरं करुणावतारं सद्दारसारं भुजगेन्द्रहारं वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि तमेव माता च पिता तमेव बन्धु च सखा तमेव विद्याधरणं तमेव सर्वं मम देवदेवः जलेनाहितैर्गणं पुष्पैः देवीदेवताधिवन्दनम् आरोग्यादिआत्माधिवन्दनं परमात्माधिवन्दनम् आराधनं हस्तो वृक्षालनम् मन्त्रपुष्पाञ्जलिः ॐ आदिजनेन देवासामि धर्मादिप्रथमान्यासन्न श्रीहनाकं महिमानः सदन्तकलपूर्वे साध्याः सन्ति देवाः पुष्पाञ्जलिर्मया दत्ता परमेश्वरे मंत्रपुष्पाणि संगीढः तेहागुणसहस्रयोजने वदन्वाहितमसि नमः सर्वतार्थाय जगदाधार्थहितवे साष्टाङ्गुह्यं प्रणमस्तु प्रयत्नेन मया कृतः अन्यथा शरणं नास्ति तमेव शरणं मम तस्मात् कारण्यभावेन रक्ष परमेश्वरे हस्ति।